मध्ये मध्ये तत्र यंत्र मध्ये न्यूनतायाः सत्वात् व्याख्यानं तत्र बाधितम् अधुना पुनः प्रारभ्यते। यतोहि यथा पूर्वमुक्तं यत्र वर्णाः इति पक्षः अर्थवन्तः अत्र तत्र साध्यम् अर्थवत्वं साध्यं वर्तते। एवमेव धातु प्रातिपदिक प्रत्यय निपातानाम् एकवर्णानाम् अर्थदर्शनात् इति हेतुः। अयं हेतुः पक्षतावच्छेदकः अर्थात् प्रत्येकं पक्षे तिष्ठति। एवं रूपेण अनुमानेन ज्ञायते एते वर्णाः अर्थवन्तः। एवं रूपेण कश्चन अनुमानप्रकारोऽपि दर्शितः इति नागेशभट्टः सूचितवान्। अर्थवन्तः वर्णाः इति विषये यथा वार्तिककारेण कथितम् अर्थवन्तो वर्णः धातु प्रातिपदिक प्रत्यय निपातानाम् एकवर्णदर्शनात्, तस्य व्याख्यानं भगवान् भाष्यकारः विदधाति। धातवः एकवर्णाः अर्थवन्तः दृश्यन्ते। एति, अध्येति, अधीते। अत्र इणगतौ धातुः तस्य एति इति रूपं चलति। एवं इक् स्मरणे धातुः भवति तस्य अध्येति इति रूपं वर्तते। इङ् अध्ययने इति धातुः तस्य अधीते इति रूपं वर्तते। एवं त्रयः धातवः अत्र एकवर्णाः दर्शिताः सन्ति। एति इणगतौ, अध्येति इक् स्मरणे सोऽपि अधिपूर्वः एव प्रवर्तते। अधीते, अधीते इत्यत्र इङ् अध्ययने धातुः। तो अत्र एते त्रयः अपि धातवः एकवर्णाः अर्थवन्तः अपि सन्ति। प्रथमस्य धातुः गतिः अर्थः, द्वितीयस्य स्मरणम् अर्थः, तृतीयस्य अध्ययनम् अर्थः। एवं यथा एते धातवः एकवर्णाः अर्थवन्तः सन्ति, अनेन ज्ञायते वर्णाः तत्र अर्थवन्तः वर्तन्ते। प्रातिपदिकानि एकवर्णानि अर्थवन्ति सन्ति। यथा आभ्यां यद्यपि इदं शब्दः वर्तते तस्य इदभागस्य लोपे तत्र अकारस्य दीर्घादिकार्ये कृते सुप्च इत्यनेन आभ्याम् इत्यत्र एभि इत्यत्र एत्वे सति एभिः इति एवं रूपेण तत्र कार्यं प्रचलति। तो यः शिष्यते सः लुप्यमानार्थविधायी इति कृत्वा अत्र अवशिष्टः यः आभ्याम् इत्यत्र आकारः एभिः इत्यत्र एकारः एषु इत्यत्र एकारः सोऽपि इदं पदार्थस्य वाचकः भवति अवशिष्टोऽपि। अनया रीत्या अयमपि तत्र शब्दः प्रातिपदिकसंज्ञकः अर्थवान् वर्तते। प्रत्ययः अपि एकवर्णः अर्थवन्तः सन्ति। यथा औपगवः कापटवः इत्यत्र अणप्रत्ययः, उपगोरपत्यः पुमान्, औपगवः, कपटोः अपत्यः पुमान्, अपत्यं पुमान्, कापटवः पुमांसः कापटवः। तो एवं रूपेण अत्र प्रत्ययः यः अरूपः प्रत्ययः सोऽपि अपत्यादि अर्थं कथयति कृत्वा एवं भूताः एकवर्णाः प्रत्ययः अपि अर्थवन्तः सन्ति। निपाताः अपि एकवर्णाः अर्थवन्तः वर्तन्ते। अ अपेहि, इ इन्दः, पश्य, उ उत्तिष्ठ, अ अपक्राम। तो अत्र अकारः, इकारः, उकारः एते सर्वेपि अर्थवन्तः वर्तन्ते। तो एवं धातु प्रातिपदिक प्रत्यय निपातानाम् एकवर्णानाम् अर्थदर्शनात् इति ज्ञायते सर्वे वर्णाः अर्थवन्तः सन्ति। अपरमपि एकं वार्तिकम् अत्र वार्तिककारः कथयति अस्मिन्नेव प्रसंगे।
वर्णवृत्तये चार्थांतर गमनात्, अर्थात वर्णस्य यदा व्यत्ययः भवति तदा भिन्नस्यापि अर्थस्य प्राप्तिर्जायते। वर्णव्यत्यये चार्थांतर गमनात् मन्यामहे अर्थवन्तो वर्णाः। यथा कूप इति शब्दः, अत्र कूपः सूपः यूपः, तत्र ककाराभावे सकारोपजने सकारस्य तत्र स्थापने सति तत्र सूपः इति रूपं भवति, तत्रैव सकारापगमे यकारस्य उपजने तत्र यूपः इति स्वरूपं भवति। तो कूपः सूपः यूपः इत्यत्र भिन्नः भिन्नः अर्थः वर्तते, केवलम् एकस्य वर्णस्य तत्र व्यत्ययः भवति। यतः कूपः इति सककारेण कश्चित् अर्थः गम्यते, कूपरूपः। सूप इत्यत्र ककारापाये सकारोपजने च कश्चन सूपरूपः अर्थः, कूपरूपः अर्थः तत्र गच्छति, सूपरूपः अर्थः तत्र आगच्छति। एवं यूप इत्यत्रापि ककार सकारापाये यकारोपजने अर्थान्तरस्य प्राप्तिर्भवति, भिन्नः अर्थः तत्र ज्ञायते। तो अनेन ज्ञायते यः कूपे कूपार्थः सः ककारस्य, यः सूपे सूपार्थः स सकारस्य, यः यूपे यूपार्थः स यकारस्य वर्तते इति प्रतीतिः भवति। यतोहि सककारेणैव कूप शब्दस्य कूपार्थः भवति, स यकारेण यूप शब्दस्य यूपार्थः भवति, स सकारेण यूप सूप शब्दस्य सूपार्थः भवति। तस्य अभावे, तस्य वर्णस्य अभावे सः अर्थः तस्मात् न लभ्यते। अनेन ज्ञायते अर्थवन्तः वर्णाः इति। अपरोपि एकः हेतुः वदति कात्यायनः, वर्णानुपलब्धौ च अनर्थगतेः, वर्ण अनुपलब्धौ च अनर्थगतेः मन्यावहे अर्थवन्तो वर्णाः। यदा सः वर्णः तत्र न भवति तर्हि तस्य भिन्नस्य अर्थस्य प्राप्तिः भवति, अभिलषितस्य अर्थस्य प्राप्तिर्न भवति। यदा वृक्षः इति शब्दः, वृक्षः इत्यत्र वकारः नोच्चार्यते चेत् तर्हि वृक्षः इति भवति, तर्हि वृक्षस्य अर्थस्य प्राप्तिर्न भवति। वृक्ष इति पदेन कस्यचित् भिन्नस्य अर्थस्य प्राप्तिर्भवति। एवं काण्डीर इति शब्दः, काण्डीर इति शब्देन तत्र काण्डीरः अर्थः गम्यते चेत् ककारः तत्र अपनीयते, तदा आण्डीरः इति शब्दः भवति, तस्य कश्चन भिन्नः अर्थः वर्तते। तो अत्र किं भवति, वृक्ष इत्यत्र सवकारेण कश्चित् अर्थः गम्यते, वृक्ष इत्यत्र वकारापाये सः अर्थः न गम्यते, कश्चिन् भिन्नः अर्थः गम्यते। एवं काण्डीर इत्यत्र सककारेण कश्चित् काण्डीररूपः अर्थः गम्यते, ककारापाये आण्डीर इत्यादिना सः अर्थः नावगम्यते, कश्चन भिन्नः अर्थः गम्यते। अनेनापि ज्ञायते यत् वर्णाः अर्थवन्तः भवन्ति। अत्र प्रश्नः भवति, वर्णानुपलब्धौ च अनर्थगतेः इति वाक्यं, तत्र अनर्थगतेः इति पदं वर्तते। अनर्थगतेः इत्यस्य तात्पर्यं भवति सामान्यरूपेण अनर्थगति, अर्थ न अर्थगति इति अनर्थगति। अर्थगति नाम अभीष्टस्य अर्थस्य संप्राप्तिः, अनर्थगति नाम अभीष्टस्य अर्थस्य अप्राप्तिः। एवं रूपेण कश्चन अर्थः गम्यते। तत्र अनेन अनर्थगति इत्यस्य अनर्थस्य प्राप्तिः इत्यपि तत्र अनर्थस्य एतस्य किं तात्पर्यं भविष्यति। अनर्थस्य नाम तत्र विपत्तेः अपि प्राप्तिभ्या भवेत् इत्यपि कश्चन अर्थः आगच्छेत् चेत् तर्हि तं सर्वमपि विकल्पं वारयितुम् अत्र भगवान् भाष्यकारः आक्षेपं विदधाति। किं तर्हि उच्यते अनर्थगति इति, न साधीया ही अर्थस्य गतिर्भवति। तो अनर्थगति इत्यस्य किं तात्पर्यं, भाष्यकारः वदति
न साधीया ही अत्र अर्थस्य गतिर्भवति। साधीय इत्यस्य किं तात्पर्यम्? साधीय इत्यस्य साधीयः न साधीयः ही अत्र अर्थस्य गतिर्भवति। अत्र यह अभीष्टः अर्थः सः तस्य अर्थस्य प्राप्तिर्न भविष्यति, अन्यस्थलीय अर्थस्य प्राप्ति तत्र भविष्यति। एवं एतस्य तात्पर्यम्। अत्र एवं तत्र भगवान् भाष्यकारः पुनः अपि तस्मिन् विषये वदति, एवं तर्हि इदं पठितव्यं वर्णानुक्तौ च तदर्थगतेः इति। अर्थात अनर्थगते इत्यनेन यतोहि यः अभीष्टः अर्थः वर्तते तस्य प्राप्तिर्न भवति, कदाचित् भिन्नस्य अर्थस्य प्राप्तिर्भवितुमर्हति। अतः अत्र वर्णानुक्तौ च तदर्थगतेः इति पाठः स्यात् कात्यायनस्य। पुनरपि प्रश्नः भवति, तर्हि अतदर्थगतेः इत्यस्य किं तात्पर्यम्? तदा उच्यते तस्यार्थः तदर्थः, तदर्थस्य गतिः तदर्थगतिः, न तदर्थगतिः इति अतदर्थगतिः इति अतदर्थगतेः। तस्य अर्थः तदर्थः, तस्य पदस्य यः अर्थः मुख्यार्थः स तदर्थः, तदर्थस्य मुख्यार्थस्य गतिः प्राप्तिः तदर्थगतिः, न तदर्थगतिः न मुख्यार्थस्य प्राप्तिः इति अतदर्थगतिः इति अतदर्थगतिः इति तात्पर्यम्। अथवा भिन्नः अपि एतस्य विग्रह कर्तुं शक्यते। स चासौ अर्थः इति तदर्थः, कर्मधारय समासः, पूर्वं षष्ठी समासः, अत्र कर्मधारय समासः। स चासौ अर्थः इति तदर्थः, तदर्थस्य गतिः तदर्थगतिः। सः अर्थः इत्यस्य किं तात्पर्यं? सः अभीष्टः अर्थः यः लब्धः वर्तते तस्मात्। तो सः अर्थः इति तदर्थः, तदर्थस्य गतिः तदर्थगतिः, न तदर्थ इति अतदर्थगतिः इति अतदर्थगतेः। एवं रूपेण तो तदर्थ सोऽर्थः अर्थात् प्रकृत्यर्थ, प्रकृतः अर्थः, यह अर्थ तत्र सम्यक्तया अस्माभिः प्राप्यते तेन शब्देन, सप्रकृतार्थः। तत्र उच्यते तर्हि वर्णानुपलब्धौ चातर्थगतेः इत्येव पाठः भवेत्, वर्णानुपलब्धौ चानर्थगतेः इति पाठः वा भवेत्। किं भवेत्? यतोहि मुख्यः पाठः यः वर्तते सा वर्णानुपलब्धौ चानर्थगतेः इति पाठः वर्तते। अथ च तत्र भगवता भाष्यकारेण विचारितः पाठः वर्णानुपलब्धौ च तदर्थगतेः इति वर्तते। तो स्वयमेव भगवान् भाष्यकारः अत्र उच्यते, कथयति, स तर्हि तथा निर्देशः कर्तव्यः, स तर्हि तथा निर्देशः कर्तव्यः न कर्तव्यः। उत्तर पदलोपो अत्र द्रष्टव्यः, तद्यथा उष्ट्रमुखमयि मुखम् अस्य उष्ट्रमुखः करमुखः एवं अतदर्थगतेः इति अनर्थगतेः इत्यर्थः। एतस्य विचारस्य मुख्यं तात्पर्यं किं वर्तते? अत्र एवमस्ति यत् महाभाष्य व्याख्यान समये तत्र अनेके शिष्याः तत्र आसन्। तो तेषां शिष्याणां मध्ये मध्ये काश्चन जिज्ञासाः भवन्ति स्म। तासां जिज्ञासानां समाधानानां च उल्लेखः भगवता भाष्यकारेण भाष्ये विहितः। सर्वं भाष्यं सिद्धान्तत्वेन वर्तते, क्वचित् एकदेशित्वेन वर्तते, क्वचित् विचारत्वेन वर्तते, क्वचित् एवं भूताः अपि विचारः भवितुमर्हति इति दर्शयितुं वर्तते। एवमेव अत्रापि अनर्थगतेः इत्यस्य पदस्य
भिन्नार्थ से प्रतीतिर न भवेत् इति कश्चन वर्णानुपदौ चातद्गतेः इति तत्र विकल्पं न्यस्तवान्। तस्मिन् विषयेपि भगवान् भाष्यकारः तद्दृष्ट्या विचारं कृतवान्। अनन्तरं तत्र आक्षेपः उपस्थापितः स तर्हि तथा निर्देशः कर्तव्यः। अधुना भाष्यकारः समादधाति सिद्धान्तत्वेन न कर्तव्यः। उत्तरपदलोपोऽत्र द्रष्टव्यः। तद् यथा उष्ट्रमुखं मुखम् इव मुखम् अस्य इति उष्ट्रमुखः, अर्थात् उष्ट्रस्य मुखम् इति उष्ट्रमुखम्, उष्ट्रमुखम् इव मुखम् अस्य इति उष्ट्रमुखः। एवं खरस्य मुखः खरमुखः, खरमुखम् इव मुखम् अस्य असौ खरमुखः। एवमेव अत्रापि न तत्र तस्य अर्थः तदर्थः, न तदर्थः इति अतदर्थः, अतदर्थस्य गतिः इति अनर्थगतिः। एवं रूपेण कश्चन मध्यमपदलोपी समासः अत्र उदाहरणीयः, अथवा मध्यमपदलोपी पूर्वपदलोपः अत्र। यतो हि अत्र उष्ट्रमुखः इति सप्तम्यां पूर्वपदस्य उत्तरपदलोपश्च इति वचनेन अत्र पूर्वपदस्य घटकः यत् उत्तरपदं तस्य लोपः भवति। यथा उष्ट्रमुखम् इव मुखम् अस्य, अत्र उष्ट्रमुख मुख इति भवति। तो पूर्वपदं भवति उष्ट्रमुख, तस्य उत्तरं पदं वर्तते प्रथमं मुखं पदं, तस्य लोपः भवति। एवम् अत्रापि तस्य अर्थः तदर्थः, न तदर्थः इति अतदर्थः, अतदर्थस्य गतिः इति अनर्थगतिः। अत्रापि तत् इति पदस्य पूर्वपदं यद् वर्तते अतदर्थ इति, तद्घटकः यः तत्पदं वर्तते, घटकं यत् तत्पदं वर्तते तस्य लोपः भवति। अतः अत्र नुडागमस्य सत्वात् अनर्थगति इति शब्दः निष्पद्यते इति भगवता भाष्यकारस्य तात्पर्यम्। तेन अनर्थगतेः इति पदस्यापि अर्थः तथा गच्छति। अतदर्थ गतिशब्देनैव अनर्थगति इति शब्दस्य लाभः। अतः अनर्थगतयः इति यः पाठः कात्यायनस्य सः उचितः वर्तते, तत्र कश्चन दोषः नास्ति। एवं रूपेण तस्य पदस्य समाधानं भगवता भाष्यकारेण विहितम्। प्रायः कात्यायनस्य सूत्रकारस्य यानि वाक्यानि अथवा वाक्यघटकानि पदानि भवन्ति, तेषां मुख्यं तात्पर्यं यद् भवितुमर्हति तस्य विषये तथा व्याख्यानं भाष्यकारः विदधाति। चेत् जानाति लक्ष्यसिद्धये तस्य स्वरूपस्य स्थितिः तत्र सूक्ष्मा न वर्तते, तदा तस्य प्रत्याख्यानादिकमपि विदधाति भाष्यकारः इति विचारः भवति यत्र तत्र। अतएव अत्र अनर्थगते इत्यस्य तथा भूतं व्याख्यानं भगवता भाष्यकारेण विहितम्। अनन्तरं वर्तते तृतीयं हेतुवाक्यं, चतुर्थं हेतुवाक्यं संघातार्थवत्वाच्च। यतो हि प्रथमं वाक्यं वर्तते अर्थवन्तो वर्णा धातु प्रातिपदिक प्रत्ययनिपातानाम् एक वर्णदर्शनात्, द्वितीयं वर्णव्यत्यय चार्थान्तरगमनात्, तृतीयं वर्णानुपलब्धौ चानर्थगतेः, चतुर्थं चतुर्था हेतु वर्तते संघातार्थवत्वाच्च। एतस्य किं तात्पर्यं? संघातार्थवत्वाच्च मन्यामहे अर्थवन्तो वर्णा इति। यतो हि वर्णनां संघातोऽपि अर्थवान् वर्तते, वर्णोऽपि अर्थवान्। यतो हि येषां संघातः समूहः अर्थवान् वर्तते, अतः वर्णोऽपि अर्थवान् वर्तते। कथं? येषाम् अवयवः तत्र सार्थकाः न भवन्ति, तेषाम् अवयवोऽपि समुदायोऽपि सार्थकः न भवति। अतः समुदायः चेत् अर्थवान्, तर्हि अवयवोऽपि अर्थवान् वर्तते इति एतस्य तात्पर्यम्। येषां संघातः अर्थवन्तः अवयवो तेषाम् अर्थवन्तः, येषां पुनः अवयवः अनर्थकाः समुदायोऽपि अनर्थकाः भवन्ति इति दृश्यते। यथा एकश्चक्षुष्मान् दर्शने समर्थः तत्समुदायः शतमपि समर्थः। यदा कश्चन
एवं भूता जना यस्य एकमेव चक्षुः भवति तो सः दर्शने समर्थः भवति, सर्वं पश्यति। एवं शतं जनाः एक चक्षव तत्र एकनेत्राः भवन्ति चेत् तेपि तत्र दर्शने समर्थाः भवन्ति। एवमेव अपरमपि उदाहरणं वर्तते। एकश्च तिलः तैलदाने समर्थः तत्समुदायस्य कार्यपि समर्थः। यथा एकः तिलः तैलदाने समर्थः भवति तस्य समुदायोऽपि तैलदाने समर्थः भवति। किन्तु एवमपि दृश्यते येषाम् अवयवानर्थकः समुदायोऽपि तेषाम् अनर्थकः भवति। यथा एकः अन्धः दर्शने असमर्थः तत्समुदायः शतमपि असमर्थः, शतमपि अन्धः दर्शने असमर्थः भवन्ति। यथा च एका सिकता तैलदाने असमर्थः तो तत्समुदायस्य कार्य शतमपि असमर्थं भवति। एवं नास्ति यदा एका सिकता तैलदाने असमर्था तर्हि तत्र तस्य समूहः तैलदाने समर्थः स्यात्, किन्तु तस्य समूहोऽपि तैलदाने असमर्थः भवति। अनेन ज्ञायते यतो हि एते वर्णाः अर्थवन्ताः सन्ति अतः तेषां समुदायोऽपि अर्थवान् वर्तते। तो यदि तर्हि इमे वर्णाः अर्थवन्तः तत्र अधुना तत्र वर्णानाम् अर्थवत्व विषये काचन शङ्काः उपस्थापिताः वर्तन्ते। एतत्तु साधितं यत् वर्णाः सार्थकाः, सार्थकाः चेत् तर्हि अर्थवन्तः भवेयुः। तर्हि अर्थवन्तः चेत् तो अर्थवत्वम् उद्दिश्य यत् यत् कार्यं विहितं भवेत् तत्सर्वं कार्यम् अत्र स्यात्। यदि तर्हि इमे वर्णाः अर्थवन्तः अर्थवत् कृतानि प्राप्नुवन्ति। अर्थवत् कृतानि इत्यस्य किं तात्पर्यम्? अर्थवत्वम् उद्दिश्य यानि कार्याणि भवन्ति तानि सर्वाणि कार्याणि अत्र प्राप्स्यन्ति इत्यर्थः। कानि च तानि कार्याणि अर्थवत् प्रातिपदिकम् इति प्रातिपदिक संज्ञा, अर्थात आत् प्रातिपदिक संज्ञा भविष्यति। प्रातिपदिकात् इति स्वाद्युत्पत्ति। प्रातिपदिकात् इत्यस्य किं तात्पर्यम्? तो ज्ञाप प्रातिपदिकात् इति अधिकारे विद्यमानं यत् सूत्रं सौजस्मौट् इत्यनेन सुबुत्पत्ति इत्यस्य तात्पर्यम्। प्रातिपदिकम् उद्दिश्य यत् ज्ञाप प्रातिपदिकात् सूत्रस्य अधिकारः। तो प्रातिपदिकात् स्वाद्युत्पत्ति इत्यस्य किं तात्पर्यम्? अर्थात यदा एतस्य प्रातिपदिक संज्ञा भवति तर्हि तत्र ज्ञाप प्रातिपदिकात् सूत्रस्य अधिकारः सत्त्वात् सौजस्मौट् इति सूत्रेण प्रातिपदिक संज्ञकात् स्वाद्युत्पत्ति स्यात्। तेन किं भवेत्? भवतूनां प्रातिपदिक संज्ञा सुबन्तं पदं प्रातिपदिक संज्ञा सुबुत्पत्ति स्यात् तर्हि पद संज्ञा स्यात्। तत्र को दोषः? भवतूनां पद संज्ञापि तर्हि पद संज्ञा चेत् स्यात् पदस्य इति न लोपादीनि प्राप्नुवन्ति। तनलोपः प्रातिपदिकान्तस्य प्रातिपदिक संज्ञां यतनं तस्य लोपः स्यात्। अनेन सूत्रेण यत्र नकारः वर्तते तत्र लोपः स्यात्। यथा धनं वनम् इत्यत्र नकारः, नकारः नाम केवलम् अजरहितः हल् भागः नकारः, तस्य प्रातिपदिक संज्ञा भविष्यति तर्हि तस्य लोपः स्यात्। अलोपः प्रातिपदिकान्तस्य इति सूत्रेण। एवं वनम् इत्यत्रापि स्यात्। यद्यपि अत्र या विभक्तिः भवति सुरूपा दशहलङ्ग्याभ्यो इति सूत्रेण लोपस्य सत्तात् तत्श्रवणं न भविष्यति, किन्तु प्रातिपदिक संज्ञकं तु भवति, पदमपि भवति। अतः तत्र नकारस्य लोपस्य आपत्ति आगच्छति इत्येव तस्य तात्पर्यम्। अत्रोच्यते संघातस्यैक्यार्थः सुबभावो वर्णात् इति वार्तिकम्। दोष निराकरणाय वर्तते। संघातस्य एकत्वम् अर्थः तेन वर्णासु उत्पत्तिर्न भविष्यति। अर्थात् एतस्य किं तात्पर्यम्?
यत्र केवलम एक वर्णात्मकम प्रातिपदिकम संज्ञकम पदम तत्तु अर्थवत् वर्तते एव। अतः तस्मात् सुबुत्पत्त्यादिकं कार्यं भवति। किन्तु यत् वर्ण समुदाय रूपं पदं वर्तते, यतो हि पदं भिन्नं भिन्नं भवति। एक वर्णात्मकं, वर्णद्वयात्मकं, वर्णत्रयात्मकं एवं रूपेण पदानां तत्र भिन्नं भिन्नं स्वरूपं वर्तते। तेन यदा वर्णसंघात स्वरूपं वर्तते, अर्थात वर्णद्वयात्मकं, वर्णत्रयात्मकं, वर्णचतुष्टयात्मकं, वर्णपञ्चतयात्मकं स्वरूपं वर्तते पदानां, तत्र समुदायः एव तत्र एकं भवति, तस्यैव अर्थवत्ता स्वीक्रियते। संघातस्य एकत्वम् अर्थः, तो संपूर्णस्य समुदायस्य तत्र एकः अर्थः कश्चन निष्पद्यते। यथा तत्र रो इति शब्दः वर्तते, आ इति शब्दः वर्तते, म इति शब्दः वर्तते, ओ इति वर्णः वर्तते। तो रकारः पृथक्तया अर्थवान्, आकारः पृथक्तया अर्थवान्, मकारः पृथक्तया अर्थवान्, अकारः पृथक्तया अर्थवान् भवितुमर्हति। पृथक्त्वेन तत्र यस्य तादृशः प्रयोग क्वचित् वर्तते तदा तत्र अर्थवत्वमपि स्यान्नाम। किन्तु यदा एतेषां समुदायः राम इति भवति, सः समुदायः एकः भवति, तस्य कश्चन अर्थोऽपि एकः भवति। अतः तद्घटकस्य अर्थवत्वं न स्यात्, तत्सुबुत्पत्तिरपि न स्यात्। यतो हि यः एकः अर्थवान् समुदायः स एव अर्थवान्, तस्यैव अर्थवत्वम् आदाय प्रातिपदिकसंज्ञा सुबुत्पत्त्यादिकार्यं भवति। तद्घटकात् वर्णासु उत्पत्तिर्प्रातिपदिकसंज्ञादिकार्यं न भविष्यति इति संघातस्य ऐकार्थ्यात् सुबभावः वर्णात् इति एतस्य तात्पर्यम्। तेन अत्र धनं वनम् इत्यत्रापि अत्र धकाराकार नकार अनकाराकाराणां समुदायसत्त्वात् धनम् इत्येव अर्थवान् तद्घटकः, अतएव तत्र लिखितं वर्तते अन्यत्रापि शास्त्रेषु यत् समुदायः अर्थवान् समुदायः अर्थवान् भवति, समुदायस्य एकदेशः अनर्थकः भवति। अनर्थकः भवति इत्यस्य किं तात्पर्यम्? समुदाय लभ्यः यः अर्थः तम अर्थम अवयवः न कथयति, कम भिन्नम अर्थम कथयति। किंतु समुदाय घटकः समुदाय लभ्यः यः अर्थः तस्यैव सहायकः भवति, सः वर्णः इत्यस्य तात्पर्यम्। अनर्थकास्तु प्रतिवर्णम् अर्थानुपलब्धेः इति तत्र द्वितीयः पक्षः। अयं पक्षः तत्र साधितः, अर्थात् वर्णः अर्थवन्तः इत्ययं पक्षः साधितः। अधुना द्वितीयः पक्षः, यतो अर्थवन्तो वर्णाः अनर्थकाः इति तत्र विकल्पः कश्चन पूर्वं स्थापितः, तत्र उक्तं वर्तते किं पुनरिमे वर्णः अर्थवन्तः आहुषित अनर्थकाः, तो अर्थवन्तः इति पक्षः समाहितः। अधुना आहुषित अनर्थकाः इति विषये तत्र चर्चा वर्तते। अनर्थकास्तु प्रतिवर्णम् अर्थानुपलब्धेः, वर्णाः अनर्थकाः वर्तन्ते। कथं? प्रतिवर्णम् अर्थानुपलब्धेः, न हि प्रतिवर्णम् अर्थाः उपलभ्यन्ते, अर्थात् प्रत्येकं वर्णात् अर्थस्य प्राप्तिर्न भवति। किमिदं प्रतिवर्णम् इति? प्रतिवर्णम् इति शब्दस्य कः अर्थः? वर्णं वर्णं प्रति प्रतिवर्णम्। अत्र बीप्सायां प्रति वर्तते, तेन अत्र विभाव समासः प्रतिवर्णमिति भवति। बीप्सा अत्र द्योतिता वर्तते, अतएव तत्र द्विवचनं नास्ति। तत्र वर्णाः अनर्थकाः इति वक्तुं शक्यते। प्रतिवर्णं तत्र अर्थस्य अनुपलब्धिः भवति। एतस्य साधकं वार्तिकं वर्तते। वर्णव्यत्यय, तत्र द्वितीयं वार्तिकं वर्णव्यत्ययापायोपजन विकारेष्वर्थ दर्शनात्। वर्णव्यत्ययापायोजन विकारेषु अर्थदर्शनात्
मन्यामहे अनर्थकाः वर्णाः। तत्र वर्णव्यत्ययः भवति, अर्थव्यत्ययो न भवति, अर्थः स एव भवति इति कृत्वा ज्ञायते यत् वर्णः अनर्थकः। यथा कृतधातुः भवति, कृतधातोः वर्णविपर्ये त्रिक इति भवति, तेन तर्कः इति रूपं निष्पद्यते। अत्र कृतधातोः यः अर्थः सवे अर्थः तर्क इत्यस्यैव भवति, अर्थस्य भेदः न भवति वर्णविपर्ययेऽपि। तेन ज्ञायते अत्र वर्णः अनर्थकः। एवमपि कस धातुः भवति, कसि धातुः, कसि धातोः वर्णविपर्ये सिक् इति रूपं भवति। तो यः कसि धातोः अर्थः सः सिक् इत्यस्यापि अर्थः तेन सिक्ता इति रूपं सिद्ध्यति। एवमेव हिसि धातुः, हिसि हिंसायां धातुः भवति, हिसि हिंसायां धातोः इत्यस्यैव वर्णविपर्ये सिंह इति शब्दः भवति, किन्तु यः अर्थः हिस् इत्येन हिंसारूपः ज्ञायते स एव सिंह इत्येन पदेनापि तादृशः हिंसारूपः अर्थः ज्ञायते। अत्र वर्णव्यत्ययः तु अस्ति, किन्तु अर्थव्यत्ययः नास्ति। तो वर्णव्यत्ययेऽपि अर्थव्यत्ययस्य अभावात् इति ज्ञायते वर्णाः अनर्थकाः इति। एवं रूपेण लोपादिकार्येऽपि तस्य अर्थस्य अभावः न भवति। यथा हन धातुः भवति, तत्र किञ्चित् प्रत्यये परे उपधाभूतस्य आकारस्य लोपः भवति। कम हनस्य समं लोपः किङ्गित्यनङ्गि। तेन घ्नन्ति, घ्नन्तु, अघ्नन् एतानि रूपाणि भवन्ति। हन्ति, हतः, घ्नन्ति, हन्तु, हतां, घ्नन्तु एवं रूपेण तत्र रूपाणि भवन्ति। अत्र अकारस्य लोपेऽपि घ्नन्ति इत्यस्य यः अर्थः वर्तते स एव अर्थः वर्तते अकारलोपे। एवं रूपेण वर्णापायः अत्र वर्तते, किन्तु अर्थापायः नास्ति, अर्थात् अर्थः स एव वर्तते। उपजनः नाम आगमः। यथा लूय छेदने इति धातुः, तस्मात् त्रिच् प्रत्यये तुमुन् प्रत्यये कृते सति इडागमः भवति अर्धात् कस्येट् बलाद् इति सूत्रेण। तेन लविता लवितु इति रूपं जायते। यद्यपि अत्र लूय छेदने धातोः यः अर्थः लू त्रिच् इति इत्यत्र अनेन वर्तते, लू तुमुन् इत्यनेन वर्तते, स एव इड् विधाने सत्यपि लविता लवितुम् इत्यत्रापि स एव अर्थः, तस्य भिन्नः कश्चन अर्थः न भवति। अनेन ज्ञायते वर्णः अनर्थकः। एवं आदेशे सत्यपि विकारः आदेशः, आदेशे सत्यपि तत्र भिन्नार्थस्य प्राप्तिर्न भवति, अपि तु स एव अर्थः लभ्यते। यथा घातयति घातकः, अत्र कुत्वं भवति, तत्र हन घटकस्य नकार हकारस्य कुत्ते घकारः, अत्र नकारस्य तकारः, हनस्थो चिणलोः, अनेन घातयति घातकः इति रूपं जायते। यद्यपि अत्र वर्णविकारः वर्तते, किन्तु अर्थविकारः नास्ति, तत्र अर्थः स एव कल्प्यते। तो यथैव वर्णव्यत्ययोपजान विकारः भवन्ति, तदवत् अर्थव्यत्यापयोजन विकारैर्भवितव्यम्। अर्थात् यादृशम् अत्र वर्णव्यत्ययः तादृशः अर्थव्यत्ययोऽपि स्यात्, किन्तु न भवति। अनेन ज्ञायते, अनेन तत्र मन्यामहे यतो वर्णाः अनर्थकाः एव सन्ति, सार्थकाः न वर्तन्ते इति वक्तुं शक्यते। तो एवं अत्र किं स्वीकरणीयं? वर्णाः अनर्थकाः इति स्वीकरणीयं, वर्णाः सार्थकाः इति स्वीकरणीयं, किं वा स्वीकरणीयम् अत्र? तदा उच्यते उभयमिदं वर्णेषु उक्तम् अर्थवन्तः अनर्थकाः इति किमत्र न्याय्यम्? अत्र किमुचितं वर्तते? तदा उच्यते उभयम् इत्याह। उभयम् इत्याह इत्यस्य किं तात्पर्यम्?
अर्थात कुतः अर्थात अर्थवन्तो वर्णाः सन्ति अनर्थकाः सन्ति अर्थात उभयमपि न्याय्यं वर्तते। कुतः उभयं न्यायं स्वभावतः तद्यथा समानम् ईहमानानां चाधीयानानां केचित् अर्थ युज्यन्ते अपरे न चेदानीं कश्चित् अर्थवान् इति कृत्वा सर्वैः अर्थद्भिः शक्यं भवितुं कश्चित् वा अनर्थक इति सर्वैः अनर्थक इति तत्र किं अस्माभिः शक्यं कर्तुं यद्धातु प्रत्यय प्रातिपदिक निपाताः एकवर्णाः अर्थवन्तः अतो अन्यर्थकाः स्वाभाविकमेतत्। भगवान् भाष्यकारः कथयति उभयं स्वभावतः वर्तते। तद्यथा यदा समानम् ईहमानानां सातुल्यरूपेण तत्र ईहमानानाम् इच्छाकर्तॄणाम् अध्ययनं कुर्वाणानां तत्र यः गुरुः भवति सामान्येनैव सर्वान् बोधयति, किन्तु केचन सर्वम् अवगच्छन्ति, केचन तत्र अर्धं अवगच्छन्ति, केचन अल्पम् अवगच्छन्ति, केचन किमपि न अवगच्छन्ति। गुरुः सामान्येनैव सर्वान् तथैव अध्यापयति। एवमेव तत्र एवं न वक्तुं शक्यते यत् अयं सर्वं बुद्धवान् इति सर्वे बुद्धवन्तः, अथवा अयम् अर्धं बुद्धवान् इति कृत्वा सर्वे अर्धं बुद्धवन्तः, अथवा इदम् अल्पं बुद्धवान् अयम् अल्पं बुद्धवान् इति कृत्वा सर्वेपि अल्पं बुद्धवन्तः, अथवा अयं न किञ्चित् अवगतवान् अतः एते सर्वेपि न किञ्चित् अवगतवन्तः इति वक्तुं न शक्यते। एवमेव तत्र व्यवहारे यथा प्रतीतिर्भवति तथा जायते। कश्चित् अर्थवान् इति कृत्वा सर्वे अर्थवन्तः इति वक्तुं शक्यते, एवं कश्चित् अनर्थः इति कृत्वा सर्वे अनर्थः इति वक्तुं शक्यते। अनेन किं ज्ञायते? व्यवहारे यथा लभ्यते तथा एव अस्माभिः स्वीकरणीयम्। व्यवहारे किं वर्तते? व्यवहारे तावत् धातु प्रत्यय प्रातिपदिक निपाताः एकवर्णाः येषां तत्र उदाहरणं भगवता भाष्यकारेण पूर्वं प्रदत्तं, ते अर्थवत्वेन प्राप्ताः भवन्ति इति कृत्वा ते अर्थवन्तः सन्ति। अर्थात् एकवर्णात्मकाः ये धातवः सन्ति, प्रत्ययाः सन्ति, या एवं भूताः शब्दाः सन्ति, ते सर्वे अर्थवन्तः भवन्ति। किन्तु येषां तथा व्यवहारे प्रसिद्धिः नास्ति, समुदायरूपेणैव ते शब्दाः वर्णाः प्रयुक्ताः दृश्यन्ते, समुदायत्वेन अर्थवन्तः दृश्यन्ते, पृथक्तया अर्थवन्तः न दृश्यन्ते, तेषां समुदायः अर्थवान् भवति, तेषां घटकः एकः वर्णः अनर्थकः भवति। एवं तो यद्धातु प्रातिपदिक निपाताः एकवर्णाः अर्थवन्तः अतो अन्ये अनर्थकाः इत्येव सिद्धान्तः स्वाभाविकमेतत्। अर्थात् तत्र स्वाभाविकतया इत्थं ज्ञायते यत् कश्चन वर्णः तत्र एकवर्णात्मकं धातुकः धातुः यथा इण् धातुः, इक् धातुः, इंग धातु एवं रूपेण ये च अन्य धातवः एकवर्णात्मकाः सन्ति ते अर्थवन्तः सन्ति, तेषां तथा अर्थनिर्देशः धातुपाठे विहितः वर्तते। एवं प्रत्ययाः अपि प्रातिपदिकान्यपि एवं भूतानि सन्ति, किन्तु येषां तत्र एकवर्णत्वेन प्रयोगः न दृश्यते ते अनर्थकाः भवन्ति। अमुम एव पक्षम् आदाय एकाक्षरी कोशोऽपि निर्मितः, तो तेन रूपेण तदर्थ प्रदातृत्वेन यह वर्णः तत्र पठितः वर्तते कोशे, सः एकवर्णात्मकः शब्दः अर्थवान् भवति। यस्य वरुण समुदायस्य भी अर्थ प्रदाने व्यवहारे स्वरूपं दृश्यते तद्घटकः वर्णः अनर्थकः एव इत्येव स्वीकरणीयम्। तो इत्थम् एवं भूतः अत्र विचारः सञ्जातः। अद्य मध्ये तत्र व्यवधानं सञ्जातं यन्त्रस्य विकृतत्वात्। तत्र पुनः श्वः एतस्मिन् विषये चर्चा भविष्यति।
अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।